अथ ऐतरीय उपनिषद द्वितीय अध्यायः प्रथम खण्डम् पुरुषेह वा अयम् आदितो गर्भो भवति यदितन्त्रतः तदेतत् सर्वेभ्य अङ्गेभ्यस्तेजः सम्भूतमात्मन्येवात्मानं बिभर्ति तद्यदा स्त्रियां सिञ्चत्यथेन जनयति तदस्य प्रथमं जन्म तत्स्त्रिया आत्मभूयं गच्छति यथा सोमंगं तथा तस्मादेनां न हीनस्ति सा अश्रितमात्मानाम् अत्र गतं भावयति सा भावयित्री भावयितव्या भवति तं स्त्री गर्भविभर्ति सो अग्रे एव कुमारम् जन्मनो अग्रे अधिभावयति स यत्कुमारं जन्मनो अग्रे अध्वो भावयत्या आत्मन आत्मानमेव तद्भावयति ईशां लोकानां सन्तत्या एवं सन्तता हि मे लोकास्तदस्य द्वितीयं जन्म संसारी जीवः प्रथमतः पुरुषस्य शरीरे शुक्रात्मकं गर्भरूपं च भवति अर्थात् शुक्रम् आश्रित्य तिष्ठति सकल अवयवात् निष्पन्नः सारस्वरूप स्नायुभुक्त निष्पन्नं सारस्वरूपं स्वात्मभूतम् उक्तं शुक्रं पुरुषं स्वस्य शरीरे धारयति उक्त रेतः स्त्रीषु गर्भरूपेण जन्म नयति अस्य रेतरूपेण निर्गमनं हि प्रथमजन्म अतः अत्रैव निगदितमस्ति उक्त निषिक्तं रीतः स्त्रिया सह आत्म अभिन्नतां प्राप्नोति यथा स्त्रियः स्वस्य अंगं तद्रूपं तदर्थं गर्भवती मातरं गर्भपीडां न जनयति तथैव गर्भवत्याः उदरे प्रविष्टपुरुषः रेतरूपम् आत्मानं पोषयति क्रमशः ओ अत्र भवतां भवतीनां च विनीतशतपथिरवीन्द्रः